ॐ सूर्याय नमः। ॐ अरुणाय नमः। ॐ भास्कराय नमः। ॐ प्रभाकराय नमः। ॐ आदित्याय नमः। ॐ लोकचक्षुषे नमः। ॐ मार्ताण्डाय नमः। ॐ भानवे नमः। ॐ दिवाकराय नमः। ॐ द्वादशात्मने नमः। ॐ हिरण्यगर्भाय नमः। ॐ हरिदस्वाय नमः। ॐ सहस्रकिरणाय नमः। ॐ सप्तसप्तिमार्गाय नमः। ॐ तिमिरोन्मथनाय नमः। ॐ शम्भाय नमः। ॐ त्वष्टे नमः। मारीचये नमः। ॐ आञ्जनेयाय नमः। ॐ मित्राय नमः। ॐ पुष्णे नमः। ॐ आर्यम्णे नमः। ॐ सवित्रे नमः। ॐ रवये नमः। ॐ भानवे नमः। ॐ खगाय नमः। ॐ पूष्णे नमः। ॐ गभस्तिमते नमः। ॐ हिरण्यरेतसे नमः। ॐ दीप्तिमते नमः। ॐ तेजसे नमः। ॐ किरणाकराय नमः। ॐ तपनाय नमः। ॐ तप्तचामीकराभाय नमः। ॐ विरोचनाय नमः। ॐ विश्वकर्मणे नमः। ॐ महातेजसे नमः। ॐ लोकेशाय नमः। ॐ त्रिलोकपूजिताय नमः। ॐ सर्वेशाय नमः। ॐ सर्वदाय नमः। ॐ सर्वदुःखविनाशकाय नमः। ॐ सर्वव्याधिनिवारकाय नमः। ॐ सर्वमङ्गलदायकाय नमः। ॐ धर्मात्मने नमः। ॐ धर्मराजाय नमः। ॐ धर्मपालकाय नमः। ॐ सत्यस्वरूपाय नमः। ॐ सत्यदेवाय नमः। ॐ सत्यप्रकाशाय नमः। ॐ विभावसवे नमः। ॐ वेदाङ्गाय नमः। ॐ वेदविदे नमः। ॐ वेद्याय नमः। ॐ वेदप्रदायकाय नमः। ॐ नित्याय नमः। ॐ नित्यविभूतिदायकाय नमः। ॐ नित्ययोगिने नमः। ॐ योगेश्वराय नमः। ॐ योगदाय नमः। ॐ योगफलप्रदाय नमः। ॐ सर्वकर्मफलदायकाय नमः। ॐ महाबलाय नमः। ॐ महावीराय नमः। ॐ महाकायाय नमः। ॐ महाप्रभवे नमः। ॐ अनादिनाथाय नमः। ॐ अनाथरक्षकाय नमः। ॐ आत्मस्वरूपाय नमः। ॐ परमात्मने नमः। ॐ परब्रह्मणे नमः। ॐ ज्योतिरूपाय नमः। ॐ ज्योतिर्गणेश्वराय नमः। ॐ भूतभावनाय नमः। ॐ भूतेशाय नमः। ॐ भूतपालकाय नमः। ॐ सृष्टिकर्त्रे नमः। ॐ स्थितिकर्त्रे नमः। ॐ लयकर्त्रे नमः। ॐ कालात्मने नमः। ॐ कालकर्त्रे नमः। ॐ कालहर्त्रे नमः। ॐ कालसाक्षिणे नमः। ॐ महाकालाय नमः। ॐ कालविभागविदे नमः। ॐ दयाकराय नमः। ॐ करुणासागराय नमः। ॐ कृपानिधये नमः। ॐ भक्तवत्सलाय नमः। ॐ भक्ताभयप्रदाय नमः। ॐ भक्तपालकाय नमः। ॐ सर्वाभीष्टप्रदाय नमः। ॐ सर्वसौभाग्यदायकाय नमः। ॐ सर्वपापप्रशमनाय नमः। ॐ सर्वदुःखनिवारकाय नमः। ॐ शुभदाय नमः। ॐ शुभदृष्टये नमः। ॐ शुभफलप्रदाय नमः। ॐ शरण्याय नमः। ॐ शरणागतवत्सलाय नमः। ॐ शान्तरूपाय नमः। ॐ शान्तिकारकाय नमः। ॐ सर्वलोकनमस्कृताय नमः। ॐ सर्वलोकप्रकाशकाय नमः। ॐ श्रीसूर्याय नमः। ॐ आदित्याय नमः। ॐ भास्कराय नमः। ॐ प्रभाकराय नमः। इति श्री सूर्यदेव अष्टोत्तरशतनामावली सम्पूर्णम्।